चामुंडेश्वरी माता की ओम अग्निर्नपादकृत्तिका नक्षत्रं देवमिन्द्रियम् इदमासं विचक्षणं हरिवासं नृसादनम् यस्य वन्दिरश्मयो यस्य केनवः यस्य ॐ अग्निर्नो देवते सविते दधातो ॐ सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधिके श्रीमन्नारायणे नमोस्तुते देवदेवसुते माता विष्णोः परमङ्गलगुंसदा पश्यन्ति सूर्यः देव दक्षिणारथम् वक्तिप्रास्योगमन्यभोऽग्रातस्वमिन्दरे विष्णोर्यः परमङ्गलम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि बुद्धि प्रचोदयात् देव्यानन्तरन्तभोगोऽस्तु देव्याः अनन्तरन्तभोगोऽस्तु अस्य श्रीमद्रान्तकोटिब्रह्माण्डनायकी विद्याशक्ति ज्ञानशक्ति क्रियाशक्ति